भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत षष्ठ स्कंधे अथ षोडशो अध्याय। श्री शुक उवाच। अथ देवर्षिराजन् सम्परेतं नृपात्मजं दर्शयित्वेति होवाच ज्ञातीनामनुशोचताम्। श्री नारद उवाच। जीवात्मन् पश्य भद्रं ते मातरं पितरं च ते सुहृदो बान्धवास्तप्ताः शुचा त्वत्कृतया भृशम् कलेवरं स्वमावेश्य शेषमायुः सुहृद्व्रतः भुङ्क्षो भोगान् पितृप्रत्तानधिष्ठिष्ठ नृपासनं। जीव उवाच। कस्मिन् जन्मन्यमी मह्यं पितरो मातरो भवन् कर्मभिर्भ्राम्यमाणस्य देवतिर्यङ्गनयोनिषु बन्धुज्ञात्यरिमध्यस्थ मित्रोदासीनविद्विषः सर्व एव हि सर्वेषां भवन्ति क्रमशो मिथः यथा वस्तूनि पण्यानि हेमादीनि ततस्ततः पर्यटन्ति नरेष्वेवं जीवो योनिषु कर्तृषु नित्यस्यार्थस्य सम्बन्धो ह्यनित्यो दृश्यते नृषु यावद्यस्य हि सम्बन्धो ममत्वं तावदेव हि एवं योगिनतो जीवः एवं योनिगतो जीवः स नित्यो निरहङ्कृतः यावद्यत्रोपलभ्येत तावत् स्वत्वं हि तस्य तत् एष नित्यो व्ययः सूक्ष्म एष सर्वाश्रयः स्वदृक् आत्ममाया गुणैर्विश्वम् आत्मानं सृजति प्रभुः न ह्यस्याति प्रियः कश्चिन् न प्रियः स्वः परोऽपि वा एकः सर्वधियां द्रष्टा कर्तॄणां गुणदोषयोः नादत्त आत्मा हि गुणं न दोषं न क्रियाफलम् उदासीनवदासीनः परावरदृगीश्वरः। श्री शुक उवाच। इत्युदीर्य गतो जीवो ज्ञात्यस्तस्य ते तदा विस्मिता मुमुचः शोकं छित्त्वात्मस्नेहशृङ्खलां निर्हृत्य ज्ञातयो ज्ञातेर्देहं कृत्वोचिताः क्रियाः तत्यजुर्दुस्त्यजं स्नेहं शोकमोहभयार्तिदं बालघ्न्यो वीडितास्तत्र बालहत्याहतप्रभाः बालहत्याव्रतं चेरुर्ब्राह्मणैर्यन्निरूपितं यमुनायां महाराज स्मरन्त्यो द्विजभाषितं स इत्थं प्रतिबुद्धात्मा चित्रकेतुर्द्विजोक्तिभिः ग्रहान्धकूपान्निष्क्रान्तः सरः पङ्कादिवद्विपः कालिन्द्यां विधिवत् स्नात्वा कृतपुण्यजलक्रियः मौनेन संयतप्राणो ब्रह्मपुत्राववन्दत् अथ तस्मै प्रपन्नाय भक्ताय प्रयतात्मने भगवान् नारदः प्रीतो विद्यामेतामुवाचः। ॐ नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः संकर्षणाय च नमो विज्ञानमात्राय परमानन्दमूर्तये आत्मारामाय शान्ताय निवृत्तद्वैतदृष्टये आत्मानन्दानुभूत्यैव न्यस्तशक्तिमूर्मये
यत्युमु आत्मानन्दानुभूत्यैव न्यस्तशक्तिर्मये नमः। हृषीकेशाय महते नमस्ते विश्वमूर्तये। वचश्चुपरते प्राप्य य एको मनसा सह अनामरूपश्चिन्मात्रः सोऽव्यान्नः सदसत्परः। यस्मिन्निदं यतश्चेदं तिष्ठत्यप्येति जायते। मृण्मयेष्विमृज्जातिस्तस्मै ते ब्रह्मणे नमः। यन्न स्पृशन्ति न विदुर्मनो बुद्धीन्द्रियाशवः अन्तर्बहिश्च विततं व्योमवत्तन्नतोऽस्म्यहम्। देहेन्द्रियप्राणमनोधियो मे यदंशविद्धाः प्रचरन्ति कर्मसु नैवान्यदालोहमिवाप्रतप्तं स्थानेषु तद्द्रष्टपदेशमेति। ॐ नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये। सकल सात्वत परिबृढ़ निकरकर कमलकुन्मलोपलालित चरणारविंद युगल परम परमेष्ठिन् नमस्ते। श्री शुक उवाच। भक्तायै तां प्रपन्नाय विद्यामादिश्य नारदः ययावङ्गिरसा साकं धाम स्वयंभुवं प्रभो। चित्रकेतुस्तु विद्यां तां यथा नारदभाषितां धारयामास सप्ताहं भक्षः सुसमाहितः। ततश्चासप्तरात्रान्ते विद्यया विद्याधराधिपत्यं सा लेभे प्रतिहतं नृपः। तत्कतिपयाहोभिर्विद्ययेद्धमनोगतिः जगाम देवदेवस्य शेषस्य चरणान्तिकं। मृणालगौरं क्षितिवाससं स्फुरत् किरीटकेयूरकटित्रकङ्कणं प्रसन्नवक्त्रारुणलोचनमृतं ददर्श सिद्धेश्वरमण्डलैः प्रभुं। तद्दर्शनध्वस्तसमस्तकिल्बिषः स्वच्छामलान्तः कर्णोऽभ्ययान्मुनिः। प्रवृद्धभक्त्या प्रणयाश्रुलोचनः प्रहृष्टरोमानं मदादिपुरुषं। स उत्तमश्लोकपदाब्जविष्टरं प्रेमाश्रुलैषूरूपमेहयन्मुहुः। प्रेमोपरुद्धाखिलवर्णनिर्गमो नैवाशक्तं प्रशमीडितुं चिरं। ततः समाधाय मनोमनीषया बभाष एतत् प्रतिलब्धवागसौ। नियम्य सर्वेन्द्रियबाह्यवर्तनं जगद्गुरुं सात्वतशास्त्रविग्रहं। चित्रकेतुरुवाच। अजितजितः सममतिभिः साधुभिर्भवान् जितात्मभिर्भवता विजितास्तेऽपि च भजता। इसको फिर से पढ़ देते हैं। अजितजितः सममतिभिः साधुभिर्भवान् जितात्मभिर्भवता विजितास्तेऽपि च भजतां कामात्मनां य आत्मदोति करुणः। तव विभवः खलु भगवन् जगद उदय स्थितिलयादीनि विश्वसृजस्ते अंशांशास्तत्र मृषा स्पर्धन्ते पृथग्भिमत्या। परमाणुपरं महतो त्वमाद्यन्तान्तरवर्ती त्रयविधुरः। आदावन्तेऽपि च सत्त्वानां यद् ध्रुवं तदेवान्तरालेऽपि। चित्यादिभिरेष किलावृतः सप्तभिर्दशगुणोत्तरैर्
अण्डकोशः यत्र पतत्यणुकल्पः सहाण्डकोटिकोटिभिस्तदनन्तः विषयतृषो नरपशवो य उपासते विभूतिर्न परं त्वां तेषामाशिष ईश तदनु विनश्यन्ति यथा राजकुलं कामधियस्त्वयि रचिता न परं रोहन्ति यथा करम्भबीजानि ज्ञानात्मन्यगुणमये गुणगणतोष्यद्वन्द्वजालानि जितमजित तदा भवता यदाह भागवतं धर्ममनवद्यं निष्किञ्चनाये मुनये आत्मा रामा यमुपाश्रितेपवर्गाय विसम्मतिर्न यत्र नृणां त्वमहमिति मम त्ववेति च यदन्यत्र विषमधिया रचितो यः स ह्यविशुद्धः क्षयिष्णुर्धर्मबहुलः कः क्षेमो निजपरयोः कियानर्थः स्वपरद्रोहाधर्मेण स्वद्रोहात् तव कोपः परसम्पीडया च तथा धर्मः न व्यभिचरति तवेक्षा यया ह्यभिहितो भागवतो धर्मः स्थिरचरसत्त्वकदम्बेष्व पृथग् धियो यमुपाश्रिते त्वार्याः न हि भगवन्न घटितमिदं त्वद्दर्शनान्न नृणामखिलपापक्षयः यन्नाम शक्रश्रवणात् पुल्कसकोऽपि विमुच्यते संसारात्। अथ भगवन् वयमधुना त्वदवलोकपरिमृष्टाशयमलाः सुरऋषिणा यदुदितं तावकेन कथमन्यथा भवति विचितम् अनन्तसमस्तं तौ जगदात्मनो जनैरिहाचरितं विज्ञाप्यं परं गुरोः कियदिव सवितुरिव खद्योत्यैः नमस्तुभ्यं भगवते सकलजगत्स्थितिलयोदयेशाय दुर्वसितात्मगतये कुयोगिनां भिदा परमहंसाय यं वै स्वसन्तमनुविश्वसृजः स्वसन्ते यं चेकितानमनुचित्ते उच्चकन्ते भूमण्डलं सर्षपायति यस्य मूर्ध्नि तस्मै नमो भगवतेस्तु सहस्रमूर्ध्ने। श्री शुक उवाच संस्तुतो भगवानेव मनन्तस्तमभाषत विद्याधरपतिं प्रीतिश्चित्रकेतुं कुरुद्वः। श्री भगवान उवाच यन्नारदाङ्गिरोभ्यां ते व्याहृतं मेनुशासनं संसिद्धोऽसि तया राजन् विद्यया दर्शनाच्च मे अहं वै सर्वभूतानि भूतात्मा भूतभावनः शब्दब्रह्म परं ब्रह्म ममोभे शाश्वती तनु लोके विततमात्मानं लोकं चात्मनि सन्ततम् उभयं च मया व्याप्तं मयि चैवोभयं कृतं यथा सुषुप्तः पुरुषो विश्वं पश्यति चात्मनि आत्मानमेकदेशस्थं मन्यते स्वप्न उत्थितः एवं जागरणादीनि जीवस्थानानि चात्मनः मायामात्राणि विज्ञाय तद्द्रष्टारं परे स्मरेत् येन प्रसुप्तः पुरुषः स्वापं वेदात्मनस्तथा सुखं च निर्गुणं ब्रह्म तमात्मानमवेहि माम् उभयं स्मरतः पुंसः प्रश्वाप प्रतिबोधयोः अन्वेति व्यतिरिच्येत तज्ज्ञानं ब्रह्म तत्परं यदेतद्विस्मृतं पुंसो
मद्भावं भिन्नमात्मनः ततः संसार एतस्य देहादेहो मृतिर्मृतिः लब्ध्वेह मानुषीं योनिं ज्ञानविज्ञानसम्भवान् आत्मानं यो न बुध्येत न कुचिच्छमाप्नुयात् स्मरत्वेहायां परिक्लेशं ततः फलविपर्ययम् अभयं चाप्यनिहायां सङ्कल्पमाद्विरमेत् कविः सुखाय दुःखमोक्षाय कुर्वाते दम्पती क्रियाः ततो निवृत्तिर्प्राप्तिर्दुःखस्य च सुखस्य च एवं विपर्यय बुद्ध्वा नृणां विज्ञाभिमानिनाम् आत्मनश्च गतिं सूक्ष्मां स्थानत्रयविलक्षणां दृष्टश्रुताभिर्मात्राभिर्निर्मुक्तः स्वेन तेजसा ज्ञानविज्ञानसन्तुष्टो मद्भक्तः पुरुषो भवेत् एतावानेव योगनैपुणबुद्धिभिः स्वार्थः सर्वात्मना ज्ञेयो यत्परात्मैकदर्शनं त्वमेतच्छ्रद्धया राजन् न प्रमतो वचो मम प्रमत्तो त्वमेतच्छ्रद्धया राजन् न प्रमत्तो वचो मम ज्ञान विज्ञान संपन्नो धारयन्नासु सिद्ध्यसि। श्री शुक उवाच आश्वास्य भगवान् इत्थं चित्रकेतुं जगद्गुरुः पश्यतस्तस्य विश्वात्मा ततश्चान्तर्दधे हरिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठे स्कन्धे चित्रकेतोः परमात्मदर्शनं नाम षोडशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ सप्तदशोऽध्यायः। श्रीशुक उवाच यतश्चान्तर्हितोऽनन्तस्तस्यै कृत्वा दिशे नमः विद्याधरश्चित्रकेतुश्चचार गगने चरः सलक्षं वर्षलक्षाणां व्याहतबलेन्द्रियः स्तूयमानो महायोगी मुनिभिः सिद्धचारिणैः कुलाचलेन्द्रद्रोणीषु नानासङ्कल्पसिद्धिषु रेमे विद्याधरस्त्रीभिर्गापयन् हरिमीश्वरम् एकदा सभिमानेन विष्णुदत्तेन भास्वता गिरिशं दद्रशे गच्छन् परितं सिद्धचारिणैः आलिङ्गयाङ्कीकृतां देवी बाहुना मुनिसंसदे उवाच देव्याः शृण्वत्या जहासोच्चैस्तदन्तिके। श्री चित्रकेतुरुवाच एष लोकगुरुः साक्षात् धर्मः वक्ता शरीरिणाम् आस्ते मुख्यः सभायां वै मिथुनी भूय भार्यया जटाधरस्तीव्रतपा ब्रह्मवादिसभापतिः अङ्गीकृत्य स्त्रियं चास्ते गतहिरिः प्राकृतो यथा प्रायशः प्राकृताश्चापि स्त्रियं रहसि बिभ्रति अयं महाव्रतधरो बिभर्ति सदसि स्त्रियं। श्रीशुकोवाच भगवानपि तच्छ्रुत्वा प्रहस्यागाधधीर्नृप तूष्णीं बभूव सदसि सभ्याश्च तदनुव्रताः इत्तद्वीर्यविदुषी ब्रुवाणे बहुवशोभनं रुषाः देवी धृष्टाय निर्जितात्माभिमानिने। पार्वती उवाच अयं किम् अधुना लोके शास्तादण्डधरः प्रभु
अस्मद्विधानां दुष्टानां निर्लज्जानां च विप्रकृत न वेद धर्मं किल पद्मयोनिर्न ब्रह्मपुत्रा भृगुनारदाद्या न वै कुमारः कपिलो मनुश्च येनो निषेधन्त्यतिवर्तिनं हरम् ऐसा मनुध्येय पदाब्जयुग्मं जगद्गुरुं मङ्गलमङ्गलं स्वयं यः छत्रबन्धुः परिभूय शूरीन् प्रशास्ति धृष्टस्तदयं हि दण्डयः नायमर्हति वैकुण्ठपादमूलोपसर्पणं सम्भावितमतिः स्तब्धः साधुभिः पर्युपासितम् अतः पापीयसीं योनिम् आसुरीं याहि दुर्मते यथेह भूयो महतां न कर्ता पुत्र किल्बिषम्। श्री शुक उवाच एवं सप्तश्चित्रकेतुर्विमानाद्बर्हिषः प्रसादयामास सतीं मूर्ध्नानम्रेण भारत। श्री चित्रकेतुर उवाच प्रतिगृह्णामि ते शापम् आत्मनोऽञ्जलिनाम्बिके देवैर्मर्त्याय यत् प्रोक्तं पूर्वदिष्टं हि तस्य तत् संसारचक्र एतस्मिन् जन्तुर्ज्ञानमोहितः भ्राम्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा नैवात्मा न परश्चापि कर्ता स्यात् सुखदुःखयोः कर्तारं मन्यते प्राज्ञ आत्मानं परमेव च गुणप्रवाह एतस्मिन् कः शापः कोऽन्यवनुग्रहः कः स्वर्गो नरकः को वा किं सुखं दुःखमेव वा एकः सृजति भूतानि भगवानात्ममायया येषां बन्धं च मोक्षं च सुखं दुःखं च निष्कलः न तस्य कश्चिद्दैतः प्रतीपो न ज्ञाति बन्धुर्न परो न च स्वः समस्य सर्वत्र निरञ्जनस्य सुखे न रागः कुत एव रोषः तथापि तच्छक्तिविसर्ग येषां सुखाय दुःखाय हिताहिताय बन्धाय मोक्षाय च मृत्युजन्मनोः शरीरिणां संसृतैव कल्पते अथ प्रसादेन त्वां शापमोक्षाय भामिने यन्मन्यसे असाधुक्तं मम तच्छम्यतां सते। श्री शुक उवाच इति प्रसाद्य गिरिशौ चित्रकेतुररिन्दम जगाम स्वाभिमानेन पश्यतोः स्मयतोस्तयोः ततस्तु भगवान् रुद्रो रुद्राणीमिदमब्रवीत् देवर्षि दैत्यसिद्धानां पार्षदानां च शृण्वताम्। श्री रुद्र उवाच दृष्ट्वत्यसि शुश्रोणि हरेदद्भुतकर्मिणः माहात्म्यं भृत्यभृत्यानां निःस्पृहाणां महात्मनां नारायणपराः सर्वे न कुतश्चन बिभ्यति स्वर्गापवर्गनरकेष्वपि तुल्यार्थदर्शिनः देहिनां देहसंयोगाद् द्वन्द्वानीश्वरलीलया सुखं दुःखं रतिर्जन्म शापोऽनुग्रह एव च अविवेककृतः पुंसो ह्यर्थभेद इवात्मनि गुणदोषविकल्पश्चाभिदेव सजीवत्कृतः वासुदेवे भगवति भक्तिमुद्वहतां नृणां ज्ञानवैराग्यवीर्याणां नेह कश्चिद्व्यपाश्रयः नाहं विरिञ्चो न कुमार नारदौ न ब्रह्मपुत्रा मुनयः सुरेशाः विदाम यस्येहितमंशकांसका न तत्स्वरूपं पृथगीशमानिनः न ह्यास्यास्ति प्रियः कश्चिन्नाप्रियः स्वापरोऽपि वा आत्मत्वात् सर्वभूतानां सर्वभूतप्रियो हरिः तस्य चायं महाभागश्च
चित्रकेतुः प्रियोऽनुगः सर्वत्र समदृक्शान्तो ह्यहं चैवाच्युतप्रियः तस्मान्न विस्मयः कार्यः पुरुषेषु महात्मसु महापुरुषभक्तेषु शान्तेषु समदर्शिषु। श्रीशुक उवाच। इति श्रुत्वा भगवतः शिवस्योमाभिभाषितं बभूव शान्तधीराजन् देवी विगतविस्मया। इति भागवतो देव्याः प्रतिशप्तुमलन्तमः मूर्ध्ना संजग्रहे शापम् एतावत् साधुलक्षणं जज्ञे त्वष्टुर्दक्षिणाग्नौ दानवीं योनिमाश्रिता वृत्र इत्यभिविख्यातो ज्ञानविज्ञानसंयुतः एतत्ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसे वृत्रस्यासुरजातेश्च कारणं भगवन्मते। इतिहासम् इमं पुण्यं चित्रकेतोर्महात्मनः माहात्म्यं विष्णुभक्तानां श्रुत्वा बन्धाद् विमुच्यते य एतत् प्रातरुत्थाय श्रद्धया वाग्यतः पठेत् इतिहासं हरिं स्मृत्वा स याति परमां गतिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठ स्कन्धे चित्रकेतुशापो नाम सप्तदशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।